Welcome to Learning the Bhagavad Gita, Chapter 5, text number 1 through 14. Srimad Bhagavad Gita, Dhyan Vandan. Om Partaya Pratibodhitam Bhagavata Narayane Swayam Vyasena Gratitam Purana Munina Madhye Mahabharatam Advaitamrutavarshiniം Bhagavatiम् Ashtadasādhyayini Bambatvam Anusandadami Bhagavad Gite Bhave Dvaisinam Yam Brahma Varunendra Rudra Maruta Stunvanti Divestave Vede Sangapada Kramopanishadai Gayantiyam Samagaha Jhanavastita Dadgatena Manasa Pashyantiyam Yogino Yashyantam Navidu Surasuragana Devaya Tasmai Namaha. Jai Shri Krishna Chaitanya Prabhu Nityananda Sri Advaita Gadadhar Sivasadi Gaura Bhakta Vrinda Hare Krishna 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 Hare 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 Rama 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 Hare Hare. Chapter 5, text number 1. Arjun Uvacha Sannyasam Karmanam Krishna Sannyasam Karmanam Krishna Sannyasam Karmanam Krishna Punaryogam cha samsasi Punaryogam cha samsasi Punaryogam cha samsasi Sannyasam karmanam Krishna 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 Punaryogam cha samsasi Yat Shreya etayorekam Yat Shreya etayorekam Yat Shreya etayorekam Tanme bruhi sunishchitam Tanme bruhi sunishchitam Tanme bruhi sunishchitam Yat Shreya etayorekam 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 Tanme bruhi sunishchitam Sannyasam karmanam Krishna Punaryogam cha samsasi Yat Shreya etayorekam Tanme bruhi sunishchitam Sannyasam karmanam Krishna Punaryogam cha samsasi Yat Shreya etayorekam Tanme bruhi sunishchitam Sannyasam karmanam Krishna
पुनर्योगं च संससि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। संन्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। Chapter 5, text number 2. श्री भगवान उवाच संन्यासः कर्मयोगश्च संन्यासः कर्मयोगश्च संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ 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 निःश्रेयसकरावुभौ। संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ। संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ। तयोस्तु कर्म संन्यासात् तयोस्तु कर्म संन्यासात् तयोस्तु कर्म संन्यासात् तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते कर्मयोगो विशिष्यते कर्मयोगो विशिष्यते कर्मयोगो विशिष्यते। तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते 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 तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ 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 तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। Chapter 5, text number 3. ज्ञेयः स नित्य सन्यासी ज्ञेयः स नित्य सन्यासी ज्ञेयः स नित्य सन्यासी ज्ञेयः स नित्य सन्यासी। यो न द्वेष्टि न कांक्षति यो न द्वेष्टि न कांक्षति यो न द्वेष्टि न कांक्षति। ज्ञेयः स नित्य सन्यासी यो न द्वेष्टि न कांक्षति ज्ञेयः स नित्य सन्यासी यो न द्वेष्टि न कांक्षति ज्ञेयः स नित्य सन्यासी यो न द्वेष्टि न कांक्षति ज्ञेयः स नित्य सन्यासी यो न द्वेष्टि न कांक्षति ज्ञेयः स नित्य सन्यासी यो न द्वेष्टि न कांक्षति ज्ञेयः स नित्य सन्यासी यो न द्वेष्टि न कांक्षति। निर्द्वंद्वो हि महाबाहो निर्द्वंद्वो हि महाबाहो निर्द्वंद्वो हि महाबाहो निर्द्वंद्वो हि महाबाहो। सुखं बन्धात् प्रमुच्यते सुखं बन्धात् प्रमुच्यते सुखं बन्धात् प्रमुच्यते सुखं बन्धात् प्रमुच्यते।
निर्द्वंदो हि महाबाहो सुखम बंधात प्रमुच्यते। निर्द्वंदो हि महाबाहो सुखम बंधात प्रमुच्यते। निर्द्वंदो हि महाबाहो सुखम बंधात प्रमुच्यते। निर्द्वंदो हि महाबाहो सुखम बंधात प्रमुच्यते। निर्द्वंदो हि महाबाहो सुखम बंधात प्रमुच्यते। ज्ञेयः स नित्य सन्यासी यो न द्वेष्टि न कांक्षति। निर्द्वंदो हि महाबाहो सुखम बंधात प्रमुच्यते। ज्ञेयः स नित्य सन्यासी यो न द्वेष्टि न कांक्षति। निर्द्वंदो हि महाबाहो सुखम बंधात प्रमुच्यते। ज्ञेयः स नित्य सन्यासी यो न द्वेष्टि न कांक्षति। निर्द्वंदो हि महाबाहो सुखम बंधात प्रमुच्यते। ज्ञेयः स नित्य सन्यासी यो न द्वेष्टि न कांक्षति। निर्द्वंदो हि महाबाहो सुखम बंधात प्रमुच्यते। Chapter 5, text number 4. सांख्य योगो पृथक बालाः। सांख्य योगो पृथक बालाः। सांख्य योगो पृथक बालाः। सांख्य योगो पृथक बालाः। प्रवदन्ति न पंडिताः। प्रवदन्ति न पंडिताः। प्रवदन्ति न पंडिताः। प्रवदन्ति न पंडिताः। सांख्य योगो पृथक बालाः। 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 प्रवदन्ति न पंडिताः। एकमप्यास्थितः सम्यक्। एकमप्यास्थितः सम्यक्। एकमप्यास्थितः सम्यक्। एकमप्यास्थितः सम्यक्। उभयोर्विन्दते फलम्। उभयोर्विन्दते फलम्। उभयोर्विन्दते फलम्। उभयोर्विन्दते फलम्। एकमप्यास्थितः सम्यक्। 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 उभयोर्विन्दते फलम्। सांख्य योगो पृथक बालाः। प्रवदन्ति न पंडिताः। एकमप्यास्थितः सम्यक्। उभयोर्विन्दते फलम्। सांख्य योगो पृथक बालाः। प्रवदन्ति न पंडिताः। एकमप्यास्थितः सम्यक्। उभयोर्विन्दते फलम्। सांख्य योगो पृथक बालाः। प्रवदन्ति न पंडिताः। एकमप्यस्थितः सम्यक्। उभयोर्विन्दते फलम्। सांख्य योगो पृथक बालाः। प्रवदन्ति न पंडिताः। एकमप्यस्थितः सम्यक्। उभयोर्विन्दते फलम्। Chapter 5, text number 5. यत् सांख्यै प्राप्यते स्थानम्। यत् सांख्यै प्राप्यते स्थानम्। यत् सांख्यै प्राप्यते स्थानम्। यत् सांख्यै प्राप्यते स्थानम्। तद्योगैरपि गम्यते। तद्योगैरपि गम्यते। तद्योगैरपि गम्यते। तद्योगैरपि गम्यते। तद्योगैरपि गम्यते। यत् सांख्यै प्राप्यते स्थानम्। तद्योगैरपि गम्यते। यत् सांख्यै प्राप्यते स्थानम्। तद्योगैरपि गम्यते।
यत्सांख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। यत्सांख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। यत्सांख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। यत्सांख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। एकम सांख्यम च योगम च। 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 यह पश्यति सपश्यति। यह पश्यति सपश्यति। यह पश्यति सपश्यति। यह पश्यति सपश्यति। एकम सांख्यम च योगम च। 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 यह पश्यति सपश्यति। यत् सांख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। एकम सांख्यम च योगम च। यह पश्यति सपश्यति। यत् सांख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। एकम सांख्यम च योगम च। यह पश्यति सपश्यति। यत् सांख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। एकम सांख्यम च योगम च। यह पश्यति सपश्यति। यत् सांख्यै प्राप्यते स्थानं यद्योगैरपि गम्यते। एकम सांख्यम च योगम च। यह पश्यति सपश्यति। चैप्टर 5 टेक्स्ट नंबर 6। संन्यासस्तु महाबाहो। संन्यासस्तु महाबाहो। संन्यासस्तु महाबाहो। संन्यासस्तु महाबाहो। दुःखमाप्तु मयोगतः। दुःखमाप्तु मयोगतः। दुःखमाप्तु मयोगतः। दुःखमाप्तु मयोगतः। संन्यासस्तु महाबाहु। दुःखमाप्तु मयोगतः। संन्यासस्तु महाबाहो। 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 दुःखमाप्तु मयोगतः। योगयुक्तो मुनिर्ब्रह्मा। योगयुक्तो मुनिर्ब्रह्मा। योगयुक्तो मुनिर्ब्रह्मा। योगयुक्तो मुनिर्ब्रह्मा। न चिरेणाधिगच्छति। न चिरेणाधिगच्छति। न चिरेणाधिगच्छति। न चिरेणाधिगच्छति। योगयुक्तो मुनिर्ब्रह्मा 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 न चिरेणाधिगच्छति। संन्यासस्तु महाबाहो। दुःखमाप्तु मयोगतः। योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति। संन्यासस्तु महाबाहो। दुःखमाप्तु मयोगतः। योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति। संन्यासस्तु महाबाहो।
दुःखमाप्तुमयो गतः। योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। संन्यासस्तु महाबाहो दुःखमाप्तुमयो गतः। योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। Chapter 5, text number 7. योगयुक्तो विशुद्धात्मा। योगयुक्तो विशुद्धात्मा। योगयुक्तो विशुद्धात्मा। योगयुक्तो विशुद्धात्मा। योगयुक्तो विशुद्धात्मा। विजितात्मा जितेन्द्रियः। विजितात्मा जितेन्द्रियः। विजितात्मा जितेन्द्रियः। विजितात्मा जितेन्द्रियः। योगयुक्तो विशुद्धात्मा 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 विजितात्मा जितेन्द्रियः। सर्वभूतात्मा भूतात्मा। सर्वभूतात्मा भूतात्मा। सर्वभूतात्मा भूतात्मा। सर्वभूतात्मा भूतात्मा। सर्वभूतात्मा भूतात्मा। कुर्वन्नपि न लिप्यते। कुर्वन्नपि न लिप्यते। कुर्वन्नपि न लिप्यते। कुर्वन्नपि न लिप्यते। सर्वभूतात्मा भूतात्मा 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 कुर्वन्नपि न लिप्यते। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः। सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः। सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः। सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः। सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। Chapter 5, text number 8. नैव किंचित करोमीति। नैव किंचित करोमीति। नैव किंचित करोमीति। नैव किंचित करोमीति। युक्तो मन्येत तत्त्ववित्। युक्तो मन्येत तत्त्ववित्। युक्तो मन्येत तत्त्ववित्। युक्तो मन्येत तत्त्ववित्। नैव किंचित करोमीति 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 युक्तो मन्येत तत्त्ववित्।
पश्यन् शृण्वन् पृशन् जिघ्रन् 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 अश्नन् गच्छन् स्वपन् श्वसन् अश्नन् गच्छन् स्वपन् श्वसन् अश्नन् गच्छन् स्वपन् श्वसन् अश्नन् गच्छन् स्वपन् श्वसन् पश्यन् शृण्वन् पृशन् जिघ्रन् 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 अश्नन् गच्छन् स्वपन् श्वसन् नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् Chapter 5, text number 9. प्रलपन विसृजन गृह्णन् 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 उन्मिषन् निमिषन् अपि उन्मिषन् निमिषन् अपि उन्मिषन् निमिषन् अपि उन्मिषन् निमिषन् अपि प्रलपन विसृजन गृह्णन् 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 उन्मिषन् निमिषन् अपि इंद्रियान् इंद्रियार्थेषु इंद्रियान् इंद्रियार्थेषु इंद्रियान् इंद्रियार्थेषु इंद्रियान् इंद्रियार्थेषु वर्तन्त इति धारयन् वर्तन्त इति धारयन् वर्तन्त इति धारयन् वर्तन्त इति धारयन् इंद्रियान् इंद्रियार्थेषु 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 वर्तन्त इति धारयन् प्रलपन विसृजन गृह्णन् उन्मिषन् निमिषन् अपि इंद्रियान् इंद्रियार्थेषु
वर्तन्त इति धारयन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन् अपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन् अपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन् अपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्. Chapter 5, text number 10. ब्रह्मण्यादाय कर्माणि ब्रह्मण्यादाय कर्माणि ब्रह्मण्यादाय कर्माणि ब्रह्मण्यादाय कर्माणि संगम त्यक्त्वा करोति यः संगम त्यक्त्वा करोति यः संगम त्यक्त्वा करोति यः ब्रह्मण्यादाय कर्माणि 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 संगम त्यक्त्वा करोति यः लिप्यते न स पापेन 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 पद्मपत्र मिवाम्बसा पद्मपत्र मिवाम्बसा पद्मपत्र मिवाम्बसा पद्मपत्र मिवाम्बसा लिप्यते न स पापेन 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 पद्मपत्र मिवाम्बसा ब्रह्मण्यादाय कर्माणि संगम त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्र मिवाम्बसा ब्रह्मण्यादाय कर्माणि संगम त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्र मिवाम्बसा ब्रह्मण्यादाय कर्माणि संगम त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्र मिवाम्बसा ब्रह्मण्यादाय कर्माणि संगम त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्र मिवाम्बसा. Chapter 5, text number 11. कायेन मनसा बुद्ध्या कायेन मनसा बुद्ध्या कायेन मनसा बुद्धया कायेन मनसा बुद्ध्या कैवलैरिन्द्रियैरपि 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 कायेन मनसा बुद्ध्या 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 कैवलैरिन्द्रियैरपि
कायेन मनसा बुद्ध्या कैवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति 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 संगम त्यक्त्वात्मशुद्धये संगम त्यक्त्वात्मशुद्धये संगम त्यक्त्वात्मशुद्धये संगम त्यक्त्वात्मशुद्धये योगिनः कर्म कुर्वन्ति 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 संगम त्यक्त्वात्मशुद्धये कायेन मनसा बुद्ध्या कैवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगम त्यक्त्वात्मशुद्धये कायेन मनसा बुद्ध्या कैवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगम त्यक्त्वात्मशुद्धये कायेन मनसा बुद्ध्या कैवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगम त्यक्त्वात्मशुद्धये कायेन मनसा बुद्ध्या कैवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगम त्यक्त्वात्मशुद्धये कायेन मनसा बुद्ध्या कैवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगम त्यक्त्वात्मशुद्धये Chapter 5 Text number 12 युक्तः कर्म फलं त्यक्त्वा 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 शान्तिमाप्नोति नैष्टिकीम् शान्तिमाप्नोति नैष्टिकीम् शान्तिमाप्नोति नैष्टिकीम् शान्तिमाप्नोति नैष्टिकीम् युक्तः कर्म फलं त्यक्त्वा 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 शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण अयुक्तः कामकारेण अयुक्तः कामकारेण अयुक्तः कामकारेण फले सक्तो निबध्यते फले सक्तो निबध्यते फले सक्तो निबध्यते फले सक्तो निबध्यते अयुक्तः कामकारेण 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 फले सक्तो निबध्यते युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम्
अयुक्तः कामकारेण फले सक्तो निबध्यते। Chapter 5, text number 13. सर्वकर्माणि मनसा, सर्वकर्माणि मनसा, सर्वकर्माणि मनसा, सर्वकर्माणि मनसा, संन्यस्यास्ते सुखं वसी, संन्यस्यास्ते सुखं वसी, संन्यस्यास्ते सुखं वसी, संन्यस्यास्ते सुखं वसी। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसी, सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसी, सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसी। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसी, सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसी, सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसी, सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसी। नवद्वारे पुरे देहि, नवद्वारे पुरे देहि, नवद्वारे पुरे देहि, नवद्वारे पुरे देहि। नैव कुर्वन्न कारयन्, नैव कुर्वन्न कारयन्, नैव कुर्वन्न कारयन्, नैव कुर्वन्न कारयन्। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्, नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्, नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्, नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्, नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसी, नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसी, नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसी, नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसी, नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। Chapter 5, text number 14. न कर्तृत्वं न कर्माणि, न कर्तृत्वं न कर्माणि, न कर्तृत्वं न कर्माणि, न कर्तृत्वं न कर्माणि, न कर्तृत्वं न कर्माणि। लोकस्य सृजति प्रभुः, लोकस्य सृजति प्रभुः, लोकस्य सृजति प्रभुः। न कर्तृत्वं न कर्माणि, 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 लोकस्य सृजति प्रभुः। न कर्मफल संयोगम, न कर्मफल संयोगम, न कर्मफल संयोगम। स्वभावस्तु प्रवर्तते, स्वभावस्तु प्रवर्तते, स्वभावस्तु प्रवर्तते, स्वभावस्तु प्रवर्तते। न कर्मफल संयोगम स्वभावस्तु प्रवर्तते, न कर्मफल संयोगम स्वभावस्तु प्रवर्तते, न कर्मफल संयोगम स्वभावस्तु प्रवर्तते। न कर्मफल संयोगम
स्वभावस्तु प्रवर्तते न कर्मफल संयोगम स्वभावस्तु प्रवर्तते न कर्मफल संयोगम स्वभावस्तु प्रवर्तते न कर्मफल संयोगम स्वभावस्तु प्रवर्तते न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफल संयोगम स्वभावस्तु प्रवर्तते न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफल संयोगम स्वभावस्तु प्रवर्तते न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफल संयोगम स्वभावस्तु प्रवर्तते न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफल संयोगम स्वभावस्तु प्रवर्तते। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे।